ओम श्री गुरुभ्यो नमः। 33rd श्लोकम विष्णु सहस्रनामम। युगादिकृद्युगावर्तो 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 नैकमायो महाशनः नैकमायो महाशनः नैकमायो महाशनः नैकमायो महाशनः युगादिकृद्युगावर्तो नैकमायो महाशनः युगादिकृद्युगावर्तो नैकमायो महाशनः युगादिकृद्युगावर्तो नैकमायो महाशनः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो रूपश्च रूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रचिदनन्तचित् सहस्रचिदनन्तजित् सहस्र सहस्रजिदनन्त सहस्रचिद सहस्रचिदनन्तचित् सहस्रजिदनन्तजित् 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 अदृश्यो व्यक्तरूपश्च सहस्रचिदनन्तचित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचिदनन्तचित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टः इष्टो विशिष्टः शिष्टेष्टः इष्टो विशिष्टः शिष्टेष्टः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः इष्टो विशिष्टशिष्टेष्टः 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 शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः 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 क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः
क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः प्रथितः प्राणः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः प्राणदो वासवानुजः प्राणदो वासवानुजः अच्युतः प्रथितः प्राणः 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 प्राणदो वासवानुजः अपां निधि प्रतिष्ठानम् अपां निधि प्रतिष्ठानम् अपां निधिरधिष्ठानम् अपां निधिरधिष्ठानम् अपां निधिरधिष्ठानम् प्रमत्त प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अप्रमत्तः प्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः. So when we divide and when we close, either you can read like this or like that. Apam nidhiradishtanam apramatta pratisthitah, one kind. When we comment, apam nidhiradishtanam apramatta pratisthitah. Okay. अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अच्युत प्रथित प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दधरो
स्कन्दः स्कन्दधरो धुर्यो स्कन्दः स्कन्दधरो धुर्यो स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वरदो वायुवाहनः वरदो वायुवाहनः वरदो वायुवाहनः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुः वासुदेवो बृहद्भानुः वासुदेवो बृहद्भानुः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः आदिदेवः पुरन्धरः आदिदेवः पुरन्धरः आदिदेवः पुरन्धरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्धरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्धरः वासुदेवो बृहद्भानुः आदिदेवः पुरन्धरः. Here also again two ways we can say Vasudevo Bruhadbhanuhu Adideva Purandaraha, or you can combine and read Vasudevo Bruhadbhanuradi Ra. Okay, Vasudevo Bruhadbhanuradi Purandara. वासुदेवो Bruhadbhanu Vasudevo Bruhadbhanuradi Purandara. वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः. Okay. स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्धरः. अशोकस्तारणस्तारः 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 शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः. अनुकूलः शतावृत्तः
अनुकूलः शतावर्तः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः अनुकूलः शतावर्तः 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 पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः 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 अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः So tomorrow again we'll get 5 shlokas are over, no? It's okay. It will be overload for others. So now Om Sarva Shloka Akshara Dosha Nivaranam Etat Phalam Shri Vishnu Padara Vindarpanamastu Hari Om Hari Om Tat Sat.